के साथ ही कारावास पर पड़ने वाले बोझ को भी कम करता है। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्रिणः नरेन्द्रमोदिनः अद्य बिहारे यात्रा। नालन्दा विश्वविद्यालयस्य नव परिसरस्य कुर्यात् उद्घाटनं। भग्नावशेषमपि अवलोकयेत् प्रधानमन्त्री। 17 देशानां मिशन इति संस्था प्रमुखान् समेत्य अनेके प्रतिष्ठितजनाः अपि सम्मिलिताः भवेयुः। देशे प्रवर्तितः नवः प्रैषपत्रविधिनियमः जीवनं सरलं कर्तुं समाजस्य अन्तिमजनं यावत् प्राप्स्यति प्राशासनिकयोजनानां लाभः। हरियाणा राज्ये निर्वाचनात् प्राक् कांग्रेस दलस्य समस्या समेधिता। पूर्वमुख्यमन्त्रिणः बंसीलाल इत्येतस्य पुत्रवधूः किरण चौधरी कांग्रेस दलात् त्यागपत्रं प्रदत्तवती। अद्य भाजपेति दले प्रविष्टा स्यात्। मदिरा नीतिगत भ्रष्टाचार प्रकरणे आरोपिणः दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य न्यायिक निग्रहणस्य अद्य अन्तिमं दिनं। प्रकरणमालक्ष्य राउस एवेन्यू कोर्ट इत्यत्र भवेत् वादश्रवणम्। भीषणोष्ण प्रकोपं सम्मुखीकुर्वते उत्तरभारते अद्यापि उष्णलहर्याः सञ्चेतना। तत्रैव गुजरात, चेन्नई, मध्यप्रदेशानाम् अनेकेषु भागेषु वृष्टिपातेन किञ्चित् उपशमः। असम राज्ये तावत् जलौघेन दुष्प्रभाविता स्थितिः। पेरिस ओलम्पिक इति प्रतियोगितायाः प्राक् नीरज चोपड़ा इत्येतस्य अद्भुतं प्रदर्शनम्। 88.97 मीटर् मितस्य भल्लस्य उत्क्षेपक्षेपचक्रेण समं पावो नूर्मी गेम्स इति एतस्यां प्रतियोगितायां विजितवान् स्वर्णपदकम्। वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य बिहारयात्रायां भविष्यति। तत्र सः राजगीर स्थितस्य अन्ताराष्ट्रिय नालन्दा विश्वविद्यालयस्य नवनिर्मितं परिसरम् उद्घाटयेत्। प्रधानमन्त्री नालन्दा विश्वविद्यालयस्य नेट जीरो इति परिसरस्य शुभारम्भं कुर्यात्। एषः परिसरः प्रायः 4.5 एकड़ परिमिते व्याप्ते भूमिक्षेत्रे प्रायः 17.5 कोटि मूल्यव्ययेन निर्मितः अस्ति। एतेन सममेव प्रधानमन्त्री विश्वविद्यालय परिसरे पादपारोपणमपि कुर्यात्। एतदतिरिच्य प्रधानमन्त्री नालन्दायाः भग्नावशेषमपि अवलोकयेत्। अवधेयं यत् अद्यतने उद्घाटन समारोहे 17 देशानां मिशन इति संस्था प्रमुखान् समेत्य अनेके गणमान्याः उपस्थिताः भवेयुः। लोकसभा निर्वाचने अनुक्रमं तृतीयं वारं जयं प्राप्तवान् प्रधानमन्त्री नरेन्द्र मोदी प्रथमं तावत् गतदिने स्वीय संसदीय क्षेत्रं वाराणसी नगरं सम्प्राप्तः। अत्रान्तरे प्रधानमन्त्री मोदी काशी विश्वनाथ मन्दिरे पूजाम् अनुष्ठितवान्। सः सामाजिके सञ्जालपटले एक्स इत्यत्र लिखितवान् यत् काशीनगरस्थे बाबा विश्वनाथ मन्दिरे पूजां समाचर्य मनः महान् सन्तोषम् अनुभवति। बाबा काशी विश्वनाथेन समेषां देशवासिनां सुख शान्ति समृद्धि उत्तम स्वास्थ्यं कामये। तत्रैव स्वीय संसदीय क्षेत्रस्य वाराणसी नगरस्य यात्रावधौ प्रधानमन्त्री नरेन्द्र मोदी दशाश्वमेधघट्टे गंगापूजनमपि समाचरितवान्। गंगा आरतीत्यत्रापि सम्मिलितवान्। गंगा आरत्याः समापने घट्टे उपस्थिताः जनाः भारतमातुः जयघोषं कृतवन्तः अथ प्रधानमन्त्रिणम् अभिनन्दितवन्तः। अत्रान्तरे प्रधानमन्त्री उक्तवान् यत् दशाश्वमेधघट्टे मातुः गंगायाः दर्शनपूजनेन अहं नूतनाम् ऊर्जाम् अनुभवामि। माता समेषां कल्याणं कुर्यात्, देशवासिषु कृपादृष्टिं स्थापयेत्, एषा एव मदीया कामना अस्ति। केन्द्रीयायुष मन्त्रिणा प्रतापराव जाधववर्येण सूचितं यत् जून मासस्य 21 दिनाङ्के आयोजयिष्यमाणस्य 10मान्ताराष्ट्रिययोगदिवसस्य मुख्यकार्यक्रमाः श्रीनगरे आयोजयिष्यन्ते। सः अवदत् यत् शेरे कश्मीर इति सम्मेलनकेन्द्रे योगदिवसम् आलक्ष्य कार्यक्रमाः भविष्यन्ति, येषु प्रधानमन्त्री नरेन्द्र मोदी अपि भागं ग्रहीष्यति।
ज्ञातव्यमस्ति यत् अस्य वर्षस्य योग दिवसस्य विषयः अस्ति स्वयं और समाज के लिए योग अर्थात स्वात्मने समाजाय च योगः इति। इस बार का अंतर्राष्ट्रीय योग दिवस जम्मू कश्मीर के श्रीनगर में अपनी निर्धारित तिथि 21 जून 2024 को मनाया जाएगा। देश के प्रधानमंत्री श्री नरेंद्र मोदी जी जनमानस के साथ कॉमन योग प्रोटोकॉल के अनुसार सामूहिक योगाभ्यास करेंगे। केंद्रीय आयुष मंत्री प्रतापराज जाधवः नियमितरूपेण योगाभ्यासस्य लाभानां विषये सूचितवान् यत् जनान् योगाभ्यासाय च प्रार्थितवान्। सः अकथयत् यत् योगः अस्माकं पुरातनसंस्कृतेः अभिन्नाङ्गः वर्तते। राष्ट्रियजनतान्त्रिकसंयुतिः दलेन योगसंवर्धने बहुप्रयासः कृतः अस्ति। पिछले एक दशक में एनडीए सरकार ने योग को न केवल एक समग्र स्वास्थ्य व्यवस्था के महत्वपूर्ण हिस्से के रूप में स्थापित करने का प्रयास किया है, बल्कि पूरी दुनिया में योग को जनमानस की जीवन शैली में शामिल करने का काम किया है। योग जीवन को एक गहन अनुशासन प्रदान करने के साथ साथ दैनिक स्वास्थ्य की समस्याओं का सामना करने के लिए आवश्यक शारीरिक शक्ति, मानसिक संतुलन और भावनात्मक सुदृढ़ता प्रदान करता है। नियमित योग से शारीरिक स्वास्थ्य को बढ़ावा मिलने के साथ ही हमें अपने सांस्कृतिक विरासत को संरक्षित करने अवसर भी प्राप्त होता है। हरियाणायाः पूर्वमुख्यमन्त्रिणः बंसीलाल इत्येतस्य पुत्रवधूः कांग्रेसदलस्य वरिष्ठनेत्री च किरण चौधरी कांग्रेस दलात् त्यागपत्रं प्रदत्तवती। स्वीये त्यागपत्रे किरण चौधरी कथितवती यत् अहं कांग्रेस दलस्य प्राथमिकसदस्यातः त्यागपत्रं यच्छन्ती अस्मि। 4 दशकेभ्यः अहं कांग्रेस दलस्य विश्वस्तकार्यकर्त्रीरूपेण कार्यं कृतवती, अपि च बंसीलाल सुरेंद्र सिंहस्य च धरोहरम् अग्रे नीतवती। तया लिखितं यत् दुःखदः विषयः अयं यत् हरियाणा राज्ये कांग्रेस दलं केवलं मात्रम् एकव्यक्तेः सम्पत्तिरूपेण अवशिष्टमस्ति। मातृश जनानां ध्वनेः न दृश्यते किमपि स्थानं। मम उद्देश्यं जनेभ्यः कार्यमेव अस्ति। अहं नवीन प्रारम्भाय हरियाणायाः पूर्वमुख्यमन्त्रिणः बंसीलाल इत्येतस्य पुत्रवधू कांग्रेस दलस्य वरिष्ठनेत्री किरण चौधरी कांग्रेस दलात् त्यागपत्रं प्रदत्तवती। स्वीये त्यागपत्रे सा इत्थमेव सर्वं लिखितवती। गतवर्षात्मकः प्रैषपत्राधिनियमविधिः देशे प्रवर्तितः। अधिनियमस्य प्रावधानानुसारेण राज्यस्य सुरक्षा सार्वजनिकव्यवस्था सहितं भारतीयप्रैषपत्रमाध्यमेन सम्प्रेषितवस्तूनि सर्वकारेण मध्यमार्गे अपि अवरोद्धुं शक्यते। आपत्कालस्थितिम् आलक्ष्य एव कर्तुं निर्णयः एषः गृहीतः अस्ति। चिकित्सकीय प्रवेश परीक्षा नीट यूजी इत्येताम् आलक्ष्य गतदिने शीर्षन्यायालये पुनः वादश्रवणं सञ्जातम्। शीर्षन्यायालयेन राष्ट्रियपरीक्षा संस्था निर्दिष्टा यत् यदि कस्यचिदपि पक्षतः शैथिल्यं जातमस्ति तर्हि पूर्णतया तस्य निवारणं कर्तव्यम्। छात्रैः परीक्षानिमित्तं सज्जता कृता इति एतत् अस्माभिः नैव विस्मरणीयम्। अत्रान्तरे न्यायालयेन राष्ट्रियपरीक्षा संस्था कथिता यत् परीक्षा सञ्चालनाय निष्पक्षता विधेया। यदि तत्र काचित् त्रुटिः जाता चेत् स्वीकर्तव्यं तेन जनानां विश्वासः समेधते। राजधान्यां दिल्ल्याम् एतस्याः च विशिष्टभागेषु अपि प्रबलं जलसङ्कटम् अनुभूयमानमस्ति। नवदिल्ली नगरपालिका परिषदनुसारेण इदानीं लुटियन्स् दिल्ली इति स्थाने अपि जनाः जलापूर्तिसमस्याम् अनुभवन्तः सन्ति। अत्रान्तरे अवधेयं यत् प्रबलातपकारणात् जलसङ्कटम् अत्र इतोपि वर्धमानमेव दृश्यते।
दिल्ल्याः ओखला इति स्थाने तु महती गभीरा स्थितिः वर्तते। तत्र अनुदिनं जनाः जलवाहि वाहनं प्रतीक्षन्ते। एषा जलसङ्कटस्थितिः जनजीवनं महत् दुष्प्रभावयति। तावत् राष्ट्रियराजधान्याः जलमन्त्रिपदासीना आतिशिः वजीराबाद बैराज इति जलप्रबन्धनस्थलस्य निरीक्षणं कृतवती। अत्रान्तरे दिल्ली प्रशासनं जलसङ्कटम् आलक्ष्य यत्र हरियाणा प्रशासनं कट्वालोचयति तत्रैव भाजपा कांग्रेस दले आप प्रशासनम् एतस्य कृते दोषभाजनं मन्येते। पेरिस ओलम्पिक इति प्रतियोगितायाः प्राक् नीरज चोपड़ा इत्येतस्य अद्भुतं प्रदर्शनं दृष्टिं गतम्। 85.97 मीटर् मितस्य भल्लस्य उत्कृष्टक्षेपचक्रेण समं सः पावो नूर्मी गेम्स् इति एतस्यां प्रतियोगितायां स्वर्णपदकं विजितवान्। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।